शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषः स विद्वान् सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम्। शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषः स विद्वान् सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम्। शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषः स विद्वान् सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम्। शास्त्राण्यधीत्यापि शास्त्राण्यधीत्यापि भवन्ति भवन्ति मूर्खा मूर्खा यस्तु यस्तु क्रियावान् क्रियावान् पुरुषः स पुरुषः स विद्वान् विद्वान् सुचिन्तितं सुचिन्तितं चौषधमातुराणां चौषधमातुराणां न न नाममात्रेण नाममात्रेण करोत्यरोगम्। करोत्यरोगम्। शास्त्राण्यधीत्यापि भवन्ति मूर्खा शास्त्राण्यधीत्यापि भवन्ति मूर्खा शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषः स विद्वान् यस्तु क्रियावान् पुरुषः स विद्वान् यस्तु क्रियावान् पुरुषः स विद्वान् सुचिन्तितं चौषधमातुराणां सुचिन्तितं चौषधमातुराणां सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम्। न नाममात्रेण करोत्यरोगम्। न नाममात्रेण करोत्यरोगम्। शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषः स विद्वान् शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषः स विद्वान् शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषः स विद्वान् सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम्। सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम्। सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम्। शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषः स विद्वान् सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम्। शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषः स विद्वान् सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम्। शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषः स विद्वान् सुचिन्तितं चौषधमातुराणां
न नाममात्रेण करोत्यरोगम् शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषः स विद्वान् सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम्